हरिः ओम्। ॐ श्रीगुरुभ्यो नमः। श्रीस्तुतिः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। मानातीतप्रदितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावत्वरे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवतिगुणा स्तूयसे सा कथं त्वं स्तोतव्यक्त्वं दिशति भवती देहिभिस्तूयमाना तामेव त्वामनिदरगतिस्तोतुमाशंसमानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोश्रेयसे कस्य न स्यात्। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां जन्मस्तेम प्रलयरचना जङ्गमानां तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समादौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्गम् निष्प्रत्युगप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेतनवतिगुणं ध्वन्त्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः। उद्देश्यत्वं जननि भजतोरुज्जितोपातिगन्धं प्रत्यक्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन् मानसं नः पश्यन्तीषु श्रुतिषु परितसूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीश प्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाध्या तदधियुवयोरक्षसारप्रचारम् अस्येषाना त्वमसि जगत संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलति तनया विष्णुपत्नीदिरेति यन्नामानि श्रुतिपरिपणान् एवम् आवर्तयन्तः नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः आपन्नार्ति प्रशमनविदौ बद्धदीक्षस्य विष्णोः आचक्युस्त्वां प्रियसहचरीं एकमध्योपपन्नां प्रादुर्भावैरभिसमदनोः
प्रार्तुमन्वीयसे त्वं दूरोक्षिप्तैरिव मधुरता दुक्तराशेस्तरङ्गैः दत्ते शोभां हरिमरगते तावकी मूर्तिराध्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनदापा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विदतमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुदन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे बद्धसरसिजमये भद्रपीठे निषन्नाम् अम्बोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यसिञ्चन् गजेन्द्राः आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्तां शापाक्रान्ता शरणमगमन् सावरोदासुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणव्रतिभिरमृतासारनीलाम्बुवाहैः अम्बोजानामुषशिमिषताम् अन्तरङ्गैरभाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामहमहमिकां तन्वते सम्पदोगाः योगारम्भ त्वरितमनसो युष्मतैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते तनायाम् तेषां भूमेर्धनपतिगृहात् अम्बरातम्बुदेर्वा दारानिर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाकाशब्दश्रवणमुदिताः षड्विनः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरादीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाध्यामविद्याम् अम्बस्तम्भावधिगजनन ग्रामसीमान्तरेकाम् आलम्भन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोर्एकसेवाधिकारे मायालीडं विभवमखिलं मन्यमाणास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं सेवे देवी द्विदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविभतां सम्पदां पादपद्मम् यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते विदमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्त्रवात्सल्यदिग्धैः
अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते काडपतप्तं क्षणं माम् आकिञ्चन्य क्लपितमणकैर्आर्द्रयेताः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यतस् शीतलोद्धारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातसोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरभ्यदस्त्वं किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातसोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरभ्यदस्त्वं किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिदेः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्बद्धिव्या मधुविजयिनस् सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः कल्याणानामविकलनिदेः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनस् सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीस्तुतिः सम्पूर्णम् हरिः ओम्।